ॐ श्री गणेशाय नमः। एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमम्। दैत्या नानाविधा दुष्टा साधुदेवद्रुह खला। अतोऽस्य कण्ठे किञ्चित्त्वं रक्षार्थं बद्धुमर्हसि। ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनमुं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगन्तु महोदरः। नयने फालचन्द्रस्तु गजास्यस्त्वोष्ठपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धस्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुजङ्घे उरुमङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहुपाणि आशाप्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूमकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राचां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः। प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः। कौबेर्यान्निधिपः पायादीशान्यामीशनन्दनः। दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत्। राक्षसासुरभेतालग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमा स्मृति। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं। वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलो जाविकं पातु गजाश्वान्धिकटोऽवतु। गूर्जपत्रे लिखितवेदं यः कण्ठे धारयेत् सुधि। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम्। मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि। सप्तवारं जपेदेतद्दिनानामेकविंशतिः। तत्तत्फलमवाप्नोति साधको नात्र संशयः। 21वारं च पठेत् तावद्दिनानि यः। कारागृहगतं सद्यो राज्ञावध्यं च मोचये। राजदर्शनवेलायां पठेदेतत्त्रिवारतः। स राजानं वशं नीत्वा प्रकृतिश्च सभां जये। इदं गणेशकवचं कश्यपेन समीरितं। मुद्गलाय च तेनाथमण्डव्याय महर्षये। मयं सप्राह कृपया कवचं सर्गसिद्धिदं। न देयं भक्तिहीनाय
श्रद्धावते शुभम्। दैत्यानानाविधा दुष्टा साधुदेवद्रुह खला, अतोऽस्य कंठे किंचित् त्वं रक्षार्थं बद्धुमर्हसि। ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे, त्रेतायां तु मयूरवाहनमुं षड्बाहुकं सिद्धिदं, द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं, तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकशिखां पातु परमात्मा परात्परः, अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः, नयने फालचन्द्रस्तु गजास्यस्त्वोष्ठपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः, वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः, गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धस्तनौ विघ्नविनाशनः, हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः, लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुजङ्घे उरुमङ्गलमूर्तिमान्, एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहुपाणि आशाप्रपूरकः, अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु, अनुक्तमपि यत्स्थानं धूमकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु, प्राचां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः, प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः। कौबेर्यां निधिपः पायादीशान्यामीशनन्दनः, दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत्। राक्षसासुरभेतालग्रहभूतपिशाचतः, पाशाङ्कुशधरः पातु रजः सत्त्वतमा स्मृति। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं, वपुर्धनं च धान्यं च बृहान्दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा, कपिलो जाविकं पातु गजाश्वान्धिकटोऽवतु। गूर्जपत्रे लिखितवेदं यः कण्ठे धारयेत् सुधि, न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्, यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवं, मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि। सप्तवारं जपेदेतद्दिनानामेकविंशतिः, तत्तत्फलमवाप्नोति साधको नात्र संशयः। 21वारं च पठेत् तावद्दिनानि यः, कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः, स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं, मुद्गलाय च तेनाथमण्डव्याय महर्षये। मयं सप्राह कृपया कवचं सर्गसिद्धिदं, न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। दैत्यानानाविधा दुष्टा साधुदेवद्रुह खला, अतोऽस्य कंठे किंचित् त्वं रक्षार्थं बद्धुमर्हसि।
ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनमुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्यस्त्वोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धस्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे उरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राचां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यान्निधिपः पायादीशान्यामीशनन्दनः दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरभेतालग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रचः सत्त्वतमा स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गजाश्वान्धिकटोऽवतु गूर्जपत्रे लिखितवेदं यः कण्ठे धारयेत् सुधि न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः 21 वारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथमण्डव्याय महर्षये मयं सप्राह कृपया कवचं सर्गसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् दैत्यानानाविधा दुष्टा साधुदेवद्रुह खला अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनमुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा
शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगन्तु महोदरः नयने फालचन्द्रस्तु गजास्यस्त्वोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धस्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे उरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राचां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यान्निधिपः पायादीशान्यामीशनन्दनः दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरभेतालग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमा स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च बृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गजाश्वान्धिकटोऽवतु गूर्जपत्रे लिखितवेदं यः कण्ठे धारयेत् सुधि न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथमण्डव्याय महर्षये मयं सप्राह कृपया कवचं सर्गसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्।